हरे कृष्ण 81 दशकं श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते। स्निग्धां मुग्धां सततमपि तां लालयन् सत्यभामां यातो भूयः सह खलु तया याज्ञसेनी विवाहं पार्थप्रीत्यै पुनरपि मनागास्थितो हस्तिपुर्यां शक्रप्रस्थं पुरमपि विभो संविधाय गतो भूः। भद्रां भद्रां भवदवरजां कौरवेणार्थ्यमानां त्वद्वाचा तामहृता गुहनामस्करी शक्रसूनुः। तत्र क्रुद्धं बलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः। तत्र क्रीडन्नपि च यमुनाकूलदृष्टां गृहीत्वा तां कालिन्दीं नगरमगमः खाण्डवः प्रीणिताग्निः। भ्रातृत्रस्तां प्रणयविवशां देवा पैतृष्वसेयीं राज्ञां मध्ये सपति जहृषे मित्रविन्दामवन्तीं सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्दनां तां बद्ध्वा सप्तापि च वृषवरान् सप्तमूर्तिर्निमेषात्। भद्रां नाम प्रददुरथते देव सन्तर्दनाद्याः तत्सोदर्या वरदा भवतः सापि पैतृष्वसेयी। पार्थाद्यैरप्यकृतलवनं तोयमात्राभिलक्ष्यं लक्षं छित्त्वा च परमवृथाः लक्ष्मणां मद्रकन्याम् अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथत्वं सुरपतिकेरा भौमदुश्चेष्टितानि। स्मृतायातं पक्षिप्रवरमधिरूढस्त्वमगमो वहन्नङ्के भामाम् उपवनमिवारातिभवनं विभिन्दन् दुर्गाणि त्रुटितपृतनाशोणितरसैः पुरं तावत् प्राग्ज्योतिषमकुरुथा शोणितपुरं मुरस्त्वं पञ्चास्यो जलधिवनमध्यादुदपतत् सचक्रे चक्रेण प्रदलितशिरामं शुभवता चतुर्दन्तैर्दन्तावलपतिभिरिन्धानसमरं रथाङ्गेन छित्त्वा नरकमकरोस्तेर्नरकं स्तुतो भूम्या राज्यं सपति भगदत्तेस्य तनये गजं चैकं दत्त्वा प्रजिघयितनागान् निजपुरीं खलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि श्रेणामपि च धनराशिं च विपुलं भौमापाहृतकुण्डलं तददितेर्दातुं प्रयातो दिवं शक्राद्यैर्महितसमं दयितयाद्युस्त्रीषु दत्तह्रिया हृत्वा कल्पतरुं रुषाभिपतितं जित्वेन्द्रमभ्यागमः तत्तो श्रीमददोष ईदृश इति व्याख्यातुमेवाकृताः। कल्पद्रुमं सत्यभामा भुवि सृजन् द्व्यष्टसाहस्रयोषाः स्वीकृत्य प्रत्यगारं विहितबहुवपुर्लीलयन् केलिभेदैः आश्चर्यान्नारदालोकितविविधगतिः तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दश दशतनयान् पाहि वातालयेशः। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।